ओम रुद्राष्टाध्यायी श्री सूक्त। हरि ओं हिरण्यवर्णं हरिणीं सुवर्णरजतस्राजां चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदोम आवह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुखानहम् अश्वपूर्वं रथमध्यं हस्तिनादप्रमोदिनीं श्रियं देवीमुपवै श्रीर्मा देवी जुगतां कांसोस्मितं हिरण्यप्राकारामाद्रं ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णं तामिहोपवै श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं चरणं प्रपद्ये अलक्ष्मीर्मेनस्यतां त्वां वृणे आदित्यवर्णे तपसोद्धिजातो वनस्पतिस्तव वृक्षोत्तबिल्वः तस्य फलानि तपसा नुदन्तु जा अन्तरजाश्च भाव्या अलक्ष्मीः उपेतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे सुत्पिपाशामलां ज्येष्ठामलक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वं निर्णुद मे गृहात् गन्धद्वारं दुराधर्षं नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपवै श्रियं मनसः काममाकुतिं वाचः सत्यमसीमहि पशूनां रूपमन्नस्य मयि श्रीः श्रयतां यशः कर्दमेन प्रजा भूतामयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपः सृजन्तु स्निग्धानि चिल्कीतवसमे गृहे निज देवीं मातरं श्रियं वासये मे कुले आद्रां पुष्करिणीं तुष्टिं पिङ्गलं पद्ममालिनीं चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदोम आवह आद्रां यः करीणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्यमयीं लक्ष्मीं जातवेदोम आवह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योऽस्मान् विन्देयं पुरुखानहम् यः शुचिः प्रयतो भूत्वा जुहूयादाज्यमन्वहम् सूक्तं पञ्चदर्शचं च श्रीकामः सततं जपेत् पद्म्यानने पद्मविपद्मपत्रे पद्मप्रिये पद्मदलायताक्षी विश्वप्रिये विष्णुमनोनुकूले त्वत्पादपद्म्यं मयि सन्निधस्व पद्म्यानने पद्म उरु पद्म्याक्षि पद्मसम्भवे तन्मे भजसि पद्म्याक्षिजेन सौख्यं लभाम्यहम् अश्वदायी गोदायी धनदायी महाधने धनं मे जुगतं देवी सर्वकामाश्च देहि मे पुत्रपौत्रधनं धान्यं हास्यस्वास्वतरीरथं प्रजानां भवसि माता आयुक्मन्तं करोतु मे धन्मग्निर्धनं वायुर्धनं सूर्योधनं वसुः धनमिन्द्रो बृहस्पतिर्वरुणो धनमस्मिना वेनतेय सोमं पिब सोमं पिबतु वृत्रः सोमं धनस्य सोमिनो मयं ददातु सोमिनः न क्रोधो न च मात्सर्यं न लोभो न शुभामतिः भवन्ति कृत्पुण्यानां भक्त्या श्रीसूक्तजापिनां सरसिजनिलये सरोजहस्ते धवतरान् सुखगन्धामाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरि प्रसीद मह्यं विष्णुपत्नीं क्षमां देवीं माधवीं माधवप्रियां लक्ष्मीं प्रियसखीं भूमिं नमास्म्यच्युतवल्लभां महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मीः प्रचोदयात् आनन्दः कर्दमः श्रीरतिल्कीट इति विश्रुताः ऋषयः श्रियः पुत्राश्च श्रीर्देवीर्देवतामताः
ऋणरोगादिदारिद्र्य पापसुदपमृत्यवः भयशोकमनस्ताप नश्यन्तु मम सर्वदा श्रीर्वर्चस्वमायुक्यमारोग्यमाविधाच्छोपमानं महीयते धनं धान्यं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः ऋग्वेदोक्तं श्रीसूक्तं सम्पूर्णम्। ॐ